स एष आत्मा आत्मवताम् अधीश्वरः त्रयीमयो धर्ममयस्तपोमयः गतव्यलीकैः अजशङ्करादिभिः वितर्क्यलिङ्गो भगवन् प्रसीदताम्। अनन्तरं श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापति पतिर्गतिश्चान्धकवृष्टिसत्त्वतां प्रसीदतां मे भगवान् सतां पतिः इति उक्तम्। अनन्तरं यदङ्ग्रविध्यानसमाधिदौतया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति च एतत् कवयो यथा रुचि समे मुकुन्दो भगवान् प्रसीदताम्। एतद् वक्तव्यं वा पद्मावती? कुत्र अस्ति इति? अहं पुस्तकं द्रष्टुं न शक्नोमि इदानीम्। ओके ओके ओके। बहिरस्ति। अहम् आचार्य। अलेक्साण्डर् अलेक्साण्डर् वर्तते वा? आम् अहम् अस्मि। अहं मन्ये यत् प्रचोदित येन पुरा सरस्वती अभूत् श्लोकः। कः श्लोकः? प्रचोदित येन पुरा सरस्वती। समीचीनं। प्रचोदिता येन पुरा सरस्वती वितन्वता अजस्य सतीं स्थितिं हृदि स्वलक्षण प्रादुरभूत् किल स्यतः समे ऋषीणां ऋषभः प्रसीदताम्। एतदुक्तं यः विष्णुः देहेन्द्रिय अधिप्रवर्तकं हरिं प्रसादयति तत्पूर्वं ग्रन्थारम्भे सरस्वती चतुर्मुखादि प्रसादश्च अभीष्टसाधनं भवति इति पूर्वम् उक्तम् अस्माभिः। अतः इदानीम् उच्यते प्रचोदिता येन पुरा सरस्वती वितन्वता अजस्य सतीं स्थितिं हृदि। पुरा सर्गस्य आदौ अर्थात् आदौ सृष्टिकाले अजस्य अजः इत्यस्य अर्थः कः? अजो नाम आत् जातः अजः। न जायते अन्यस्मात् इति अजः। अजो नाम चतुर्मुख ब्रह्मा। अजस्य आत् परब्रह्मणः जातः अजः कः? चतुर्मुखः, चतुर्मुख ब्रह्मा। अतः अजस्य सतीं चतुर्मुखस्य हृदि सतीं सर्वचेतनेभ्यः उत्तमां स्थितिं सन्निधानलक्षणां वितन्वताम्। चतुर्मुखस्य हृदि विशेषरूपेण सान्निध्यं वर्तते। वितन्वता संस्कार उद्बोधद्वारेण विस्तारयता येन भगवता प्रचोदिता भगवान् उत्तमां स्थितिं सन्निधानलक्षणां वितन्वता संस्कार उद्बोधद्वारेण विस्तारयता येन भगवता प्रचोदिता प्रेरिता स्वलक्षणा स्वरूपभूत नित्यत्वाख्यलक्षण स्वरूपनिर्णायक षडंगाख्यलक्षणा वा सरस्वती वाक् अर्थात् इदानीम् उच्यते स्वगुरुभूतस्य व्यासरूपस्य भगवतः प्रीतिं प्रार्थयते। यद्यपि एवं व्याख्यानमपि कर्तुं शक्यते। पुरा आदिसृष्टिकाले अजस्य अन्यार्थः इदानीं पूर्वम् एकः अर्थः उक्तः, इदानीम् अन्यर्थः। अजस्य न जायते इति अजः अर्थात् उत्पत्तिशून्यस्य कस्य? सृष्टिकर्तुः नारायणस्य। नारायणस्य अजस्य इत्यस्य नारायणस्य इति अर्थः। यतः तस्य उत्पत्तिर्नास्ति, अत एव सः अजः इत्युक्तः। एवञ्च
उत्पत्तिशून्यस्य सृष्टिकर्तुः नारायणस्य हृदि हृदि नाम अंतःकरणे सतीम् अंत सृष्टिकाले यद्यपि वेदाः कुत्र आसन् यदि वेदानां नाशः भवति तर्हि सृष्टिकालानन्तरं वेदानाम् उपदेशः कथं भवति यतः स्थितस्यैव उपदेशः भवति अतः एवमुच्यते सृष्टिकालेऽपि भगवतः श्रीमन्नारायणस्य हृदि वेदाः वर्तन्ते हृदि अंतःकरणे सतीं सतीम् इत्यस्य विद्यमानां वेदवाचां स्थितिं वेद विद्यमाना का वेदवाक् एवञ्च वेदवाचां स्थितिं तत्रापि हृदि सतीं स्थितिम् अजस्य हृदि सतीं स्थितिं तदुच्यते शिक्षादि उक्तस्वर वर्णकर्मादि रूपां कालादिबलेन उत्सन्नाम् अर्थात् शिक्षादि उक्तस्वर वर्णकर्मादि रूपां स्थितिं यद्यपि वेदस्य योऽयं क्रमः वर्तते स एव क्रमः एतस्मिन् सृष्टिकाले योऽयं वेदक्रमः वर्तते स एव क्रमः तदुच्यते अस्माभिः आनुपूर्वी इति आनुपूर्व्यां पुनः व्यत्यासः कदापि न भवति अतः कालादिबलेन किञ्चिदिव उत्सन्नतां गच्छति तावदेव परन्तु भगवन्मनसि पूर्णरूपेण यथा पूर्वमासीत् तथा सृष्टिकाले इदानीमपि तथैव वर्तते एवञ्च स्थितिं स्थितिं वितन्वता विस्तारं कुर्वता एवञ्च सृष्टिकाले भगवतः श्रीमन्नारायणस्य अंतःकरणे विशेषरूपेण स्थिता भवति वेदः तस्य वेदस्य वितन्वता विस्तारं कुर्वता यत् स्वरवर्णाद्युपेतो वेदः आदिसृष्टौ नारायणस्य अंतःकरणे स्थितः यः वेदः तत् स्वरवर्णक्रमाद्युपेततयैव वेदं पुनः इदानीं सृष्टिकाले उद्धर्तुकामेन प्रचोदिता इत्यस्य उद्धर्तुकामेन भगवता येन येन इत्यस्य वेदव्यासेन येन वेदव्यासेन प्रचोदिता प्रेरिता इयं सरस्वती सरस्वती नाम वेदवाणी वेदवाणी स्वलक्षणा स्वानि लक्षणानि यस्याः सा स्वलक्षणा आ वेदवाणी स्वलक्षणा वर्तते स्वानि लक्षणानि यस्याः स्वानि लक्षणानि स्वरूपभूतानि लक्षणानि वर्तन्ते तादृशी भवति वेदवाणी आस्यतः यस्य मुखात् प्रादुरभूत् व्यक्ता अभूत् अर्थात् सृष्टिकाले भगवतः श्रीमन्नारायणस्य हृदि एव स्थिता भवति इयं वेदवाणी सैव वेदवाणी इदानीं सृष्टिकाले तन्मुखात् चतुर्मुखब्रह्मणः उपदेशरूपेण प्रादुरभूत् व्यक्ता अभूत् इत्यर्थः श्रुत्यादि संवादम् अत्र दर्शयति सः ऋषीणां ज्ञानिनां ऋषभः ऋषीणां ज्ञानिनां ऋषभः श्रेष्ठः व्यासः मे प्रसीदताम् एवञ्च ऋषीणां ज्ञानिनां यः ऋषभः श्रेष्ठः व्यासः वर्तते सः व्यासः मे प्रसीदताम् इति
अत्र व्यासस्य स्वगुरुभूतस्य व्यासस्य भगवतः प्रीतिम् इदानीं प्रार्थयते। प्रचोदिता इत्यनेन अस्य वेदोद्धरणम् इतरेषामिव न प्रणिधानादिरूप प्रयत्नसाध्यम्। अन्यै इदानीं प्रचोदिता इति कथनेन अत्र स्वसामर्थ्येनैव भगवान् एवम् एतत् करोति, अन्येषां सहायः अत्र अनावश्यकः इत्युच्यते। हरये नमः। श्रीकृष्णार्पणमस्तु। हरे नमः। हरये नमः। यः कोऽपि समागतः